विहितो गणानान्त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत शृण्वन्नोतिभिश्चेदसादनम् महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामविद्र्यवतु। सरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम श्री गुरुभ्यो नमः। हरिः ओम। इषेर्वोर्जेर्वायवत्सो वायवस्तदेवो वत्सविता प्रार्पयतु श्रेष्ठतमाय कर्मणः आप्यायद्भवद्भिया देवभागमोर्जस्वते पयस्वते प्रजापतिरनमीवायक्ष्मामावस्तेन ईशतमागशतं स्वानुग्रस्य भेदः परिवावृणत्वध्रुवा अस्मिन् गोपतो यजमानस्य पशोन्पाहि यज्ञस्य दोषदशि प्रत्युष्टं रक्षप्रत्युष्टालातय प्रेयमगा शिषणा बलिरच्च मनुला कृता स्वदया वितष्टा वहन्ति कवयः पुरस्तात् देवेभ्यो जुष्टमिह परिहिरासदे देवानां परिश्रोतमसि वर्षवृद्धमसि देवबलिर्मा त्वां मातिर्यत्पर्वतेराध्या समानचेताले मारिषं देवबलिर्शतबलशं विरोहसहस्रबलशाभिभयगोरुहेम पृथिव्या संवृजः पाहि सुसंवृता त्वा संभराम्यदित्यैलास्नासीन्द्राण्यै सन्नहनं भूषाते ग्रन्थिं रत्नातु ससेवास्तादिन्द्रस्य त्वा बाहुभ्यामुद्यच्छे बृहस्पतेर्महोर्ताहराम्युर्वन्तरिक्षमन्विहिदेवन्दममसे शुन्धद्वन्द्देव्याय कर्मणे देवयज्ञायै मातरिष्मनो घर्मो सिद्ध्यौरसि विसर्गसि विश्वधायासि परमेण धाम्नादृगं वसोनां पवित्रमसि शतधारं वसोनां पवित्रमसि सहस्रधारगो हुतस्तोपाग्रप्सोऽग्नये बृहदेनाकाय स्वाहाद्या वा पृथिवेभ्या पुंसा विश्वाय सा विश्वव्यथा विश्वकर्मा संप्रच्छद्वमृतावलीरोर्मिणेर्मधुमत्तमा मन्द्राधनस्य साधये सोमेन त्वातलक्ष्मीन्द्राय दधि विष्णो हव्यगो रक्षस्व। कर्मणेवान् देवेभ्यश्च केयं वेषाय त्वा प्रत्युष्टो रक्ष प्रत्युष्टारादयो धूरसि धोर्वधोर्वन्नयोर्वदयोऽस्मान् धोर्वतिदन्धोर्वयं वयं धोर्वामस्त्वं देवानामसि सस्नितमं वप्रितमं जुष्टतमं वन्दितमं देवभूतममकृतमसि अभिर्दानं दृगं वस्वमाह्वार्मित्रस्य त्वा चक्षुषा प्रेक्ष्ये माभेर्मा संवित्ता मा त्वायिममुरुवादाय देवस्य त्वा सविदुः प्रसवेशिनोर्बाहुभ्याम् ओष्णाहस्ताभ्यामग्नये जुष्टं निर्वपां यज्ञे सोमाभ्यामिदं देवानामिदं नः सहस्पात्यै त्वा नारायै सुवरभिविच्चेदं वैश्वानरं ज्योतिर्गृगं
द्वर्याद्या वा पृथिव्योर्मन्तरिक्षमव्यज्यनित्या स्वपस्ये साधयाम्यग्ने हव्यगो रक्षस्व देवो वत्सविता पुनः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिरापो देवीरग्रे यदाग्रे यज्ञपतिं धत्तयुष्मामिन्द्रो वृणेत वृत्रतोर्ये योऽयमिन्द्रमवृणेत्वं वृत्रतोर्ये प्रोक्षितास्थाग्नये वोजुष्टं प्रोक्षामग्ने सोमाभ्यामिन्दं देव्याय कर्मणे देवयज्ञाय अवधूतकं रक्षोऽवधूता प्रदित्वा पृथिवीमे श्रवणमशिवानः पत्यं प्रदित्वा दित्या स्वग्ने स्वग्ने स्वनोरसिपाचाभिसत्यनं देववीतये त्वा गृह्णाम्यत्रिशिवानस्पत्यस्य इदं देवेभ्यो हव्यकं सुषमिषमिश्वे क्षमावधोक्षमावधत्वमत्पदवैवं संकारञ्जे वर्षवृद्धं मे त्वपराभूतकं रक्ष पराभूता आराधयो रक्षसां भागो शिवाय विविनक्तु देवो वत्सविताहिरण्यवाणिः प्रतिगृह्णातो अवधूतकं रक्षोऽवधूता आराधयो दित्यास्तुरसि प्रतित्वा पृथिवीरे दिवस्कम्भनिरसि प्रतित्वा दित्यास्त्वग्वे तुधिषणासिमर्मत्या प्रतित्वा दिवस्कम्भनिर्वे तुधिषणासि पार्वते ये प्रतित्वा पार्वतिर्वे तुदेवस्य त्वा सविषुप्रसवे शिरो द्वामुग्रां पोष्णोहस्ताभ्य अधिवपामि धान्यमसि दिर्विदेवान् प्राणायत्वा पानायत्वा ध्यानायत्वा दीर्घामनप्रसिद्धिमायुषे धान्येवो वत्सविता हिरण्यवाणिः प्रतिगृह्णातो द्रष्टिरसि ब्रह्म यच्छापानेज्ञमामादञ्जयिनिष्कृभ्य जगो श्रेधा देवयजं वह निर्दग्धगो रक्ष निर्दग्धा हरातयो ध्रुवमसि पृथिवीन्द्रिगं रायद्रिगं प्रजां दृगं वज्रादानस्मै यजमानाय पर्यो वदत्रमश्चन्द्रिगं प्राणन्द्रिगं पानन्द्रिगं वज्रादानस्मै यजमानाय पर्यो धर्ममसिन्द्रिगं चक्षुन्द्रिगं श्रोत्रन्द्रिगं वसजातानस्मै यजमानाय पर्यो धर्माभिषोद्रिगं योनिन्द्रिगं प्रजान्द्रिगं वसजातानस्मै यजमानाय पर्यो प्रजामस्मै रयिमस्मै सुरादानस्मै यजमानाय पर्यो भृगोनामङ्गिरसां तवसा तप्यध्वय्यानि धन्ये कपालान्युपचिन्वन्ति वेदसः ओष्णस्तान्यपेन्द्रवायोर्वंशतां सौवपामि समापो अभ्यरग्मदसमोषधयोरसेन सको रेवतेर्जगते मधुमये विसृज्यत्वमद्यपरिप्रजातास्तनमग्रे प्रज्ञत्वं जनयत्ते स्वास्मयो रमये त्वाये सोमाग्रां भगस्य शिरोऽसि धर्मोऽसि विश्वाय रुरप्रदस्वोदये यज्ञपरिप्रददान् त्वचं गृह्णे स्वान्तरिकं रक्षोऽन्तरिकावरातयो देवत्वा सविता श्रवयर्वरिष्ये तनुवं मातिधागज्ञे हव्यगं रक्षस्वं ब्रह्मणा स्वैकताय स्वाहा विदाय स्वाहा विदाय स्वाहा आदद इन्द्रस्य बाहुरसि दक्षिणः सहस्रवृष्टिश्च दतेनायुरसि दिग्मतेगा पृथिवीदेव यजन्यो सद्यास्ते मूलं नायुगं त्रिशमपगतो पृथिव्यै गोस्थानं वर्षते योर्वदानदेव सविदः परमस्यां परामति समेन
मूलकस्तेति ब्रह्मास्वाने वसवस्त्वा परिगृह्णन्तु गायत्रेण छन्दसा रुद्रा स्वा परिगृह्णन्तु त्रैष्टुभेन छन्दसा नित्या स्वा परिगृह्णन्तु जागतेन छन्दसा देवस्य नमितस्सवे कर्म गृह्णन्ति वेदसर्गमश्रततमश्रतश्रीरसिभासि स्वदाश्रुर्वेचासि पुरा घोरस्य विश्रुवो विरश्चिन्नदादाय पृथिवी जीवदानुर्यामैरयन् चन्द्रमसि स्वदाभिस्वाद्येरासो अनुगृह्य यजन्ते प्रत्युष्टभो रक्ष प्रत्युष्टारातयोज्ञैर्वर्ते जड्लेन तेजसा निर्धवामि घोष्ठं मा निर्लक्ष्यं वाजिनं द्वादपत्नसागमं सम्माद्विवाचं प्राणं चक्षुश्वात्रं प्रजायोनिमा निर्वृक्षं वाजिने द्वादपत्नसाहीकं सम्माद्व्यासासनासौ मनसं प्रजां सौभाग्यं तनोम् अग्नेरनव्रता भूत्वा सन्नग्ये सुकृतायकम् सुव्रजसत्त्वा वयकं सुपत्नीरुपसेदिमा अग्ने सपत्नदम्भनमदप्ता सोमराध्यम् इमं विश्वाभिवरुणस्य पाशय्यमवद्नीत सविता सुखेन धातुश्चयोनौ सुकृतस्य लोके योनं मे सहपत्या करोमि समायुषा समृजया समग्रे वर्चसा पुनः सम्पत्ने पत्याहं गच्छे समात्मा तनुभा मम मयीना पयोस्योषधेन मोदकस्तस्य ते क्षीयमाणस्य निर्वपामि मयीनां पयोस्योषधेन मोदकोदब्धेन त्वचक्षुषा मे सुप्रजास्त्वाय तेजोऽधिरेजो लभ्ये अग्निस्ते गोमाविनेदग्ने त्रिग्वासि सुभोर्देवानां धामिने धामे देवेभ्यो यजुषे यजुषे भव शुक्रमसि ज्योतिरसिते ज्योतिदेवो वत्सवितात्मना त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः शुक्रं वा शुक्राय धामे धामे देवेभ्यो यजुषे यजुषे गृह्णामि ज्योतिष्ठिधाम्ने धाम्ने देवेभ्यो यजुषे यजुषे गृह्णामि कृष्णास्याखरेष्टाग्नये त्वा स्वाहा वेदिरविमहिषे त्वा स्वाहा परिगिरसि श्रुत्या त्वा स्वाहा दिवे त्वान्तरिक्षाय त्वा पृथिव्ये स्वाहा स्वधा पितृभ्यवोद्भव परिषद्यवोर्जा पृथिवी गच्छत विष्णोऽस्योपुनामेवासच्छन्देभ्यो गन्धर्वोऽस्ति विश्वावसुर्विश्वस्नादेशतो यजमानस्य परिनिर्णये इन्द्रस्य बाहुरस्य दक्षिणो यजमानस्य परिनिर्णये नितो मित्रावरुणोत्तरतः परिधत्तान् ध्रुवेण धर्मणा यजमानस्य परिनिर्णये नितं सूर्यस्वा पुरस्तात् पादुरस्यास्य नभिषस्याभिर्युवा कविर्युवन्ततुं समिदेवज्ञज्ञे निवन्दमध्वरे विशो यत्र सोमसो नागं रुद्राणामादित्यानागं सदसि चेदजोरुपभद्रवासे हृदाक्षे नाम्ना प्रियेण नाम्ना प्रियेतरसि यज्ञपतिं भागिमायजनियं भुवनमसिविप्रथस्वाग्नेयष्टनिदं नमः युक्वे यज्ञस्वाक्वयति देवयज्ञाय उपहृदेहि देवस्वा सविता क्वयति देवयज्ञाय अर्णाविष्णो मा वामवक्त्रमिषं विजिहातां मा वामसन्दाः लोकं मे लोकगतो कृणतं विष्णो सा नमसेत इन्द्रो अगृणोद्वेद्यानि समारभ्यो सोमध्वरोति विष्णुशमकृतो यज्ञपतेरिन्द्रावान् स्वाहा गर्भा
सुचरिते भजमकस्य शिराशिषं ज्योतिषां ज्योतिरन्ता वाजस्य मावसरेणाधुराभेण दग्रभेद तथा सपत्नागुं इन्द्रो मे निग्राभेणाधरागुम्बकः पञ्चनिग्रापञ्च ब्रह्मदेवानीर्धन् तथा सपत्सानिन्द्राग्ने मे विशोचेनाभ्यस्यताम् वसुभ्यस्त्वा रुद्रेभ्यस्त्वा निद्रेभ्यस्त्वास्तगं विहाणा विहन्तु वयः प्रजाया निर्मानिर्मक्षमाप्यायन्ता मा भवोषधयो मरुतां वृष्टयस्तदिवं गच्छति वो नो वृष्टिमेलया आयुष्माग्नेश्चायुर्मे पाहि चक्षुष्माग्नेश्चक्षुर्मे पाहि ध्रुवासियं परिधिमर्यदत्ता अग्ने देव पणिभिर्दीयमानः तन्द एतमनजोषं वरामिने देशप्रदपते दयाते यज्ञस्यपादौपसमिशलं जग्रस्रावभागाश्चेताभिरन्तप्रस्तवेष्टा परिषदश्च देवायमां वाचमभिविश्वे गृणन्तरास्मिन् परिषिमादयत्वमग्ने वामपन्नगृहस्य सदसि साधयामि सुम्नाय सुम्ने सुम्ने मादत्तन्दुरिदुर्यो वामग्ने सप्तायो शीतजनो पाहिमाद्यदिमः पाहि प्रसिद्धे पाहि दुरक्ते पाहि दुरत्मन्ये पाहि दुश्चरितादभिषन्नः पितृं कृणुतु शतायो निःस्वाहा देवा गातुमिदो गातुं विद्वा गातुमिदमनसत्पद इमन्नो देवदेवेश यज्ञभ्यः स्वाहा वाचे स्वाहा वाचेधा उभावामिन्द्राग्ने आहुवध्या मारादतदकमादयध्ये उभाराताराभिषाकं रयेणामुभावाजस्य धातये हुवेवा अश्रवगं हिबोधिरावत्तरापां विजामातुर्गवाघास्यालात् अथा सोमस्य प्रयते युवभ्यामिन्द्राग्ने स्वामञ्जनयामि नव्यम् इन्द्राग्नेन वधिं पुरोधासपत्नेन सोनुतन् साकमेकेन कर्मणा शमेन्द्रस्तमन्नवजातमध्येन्द्राग्निर्ग्रहणानुषेथा उवाहिवागं सुखभाजोहमे मितावाजकं सज्जौषते ज्येष्ठा वयमुत्पावतस्पथेरचण्डवाजसातये धिये मोषन्नयुज्महे वचस्पतः परिपतिं वचस्यारामेण कृतो अभ्यानडर्कम् स नो रासच्छुरुतः चन्द्राग्राध्यं धियगं देशदाधिप्रपोषा क्षेत्रस्य पतिना भयगं विटेने वदयामसे गामश्वं पोषयित्वा नो मृडाधीर्षे क्षेत्रस्य पते मधुमन्तमोर्ण्यन्धेनरिमपयो अस्मासु दुष्वा मधुश्रुतं घृतमिव सुपोतमृतस्य नः पदयो मृणयन्तो आज्ञेनय सुपतारायेण समानि विश्वानि देव वयुनानि विद्वान् योऽभ्यस्मद्युपुराणमे नाभो यच्छान्ते नम उक्तिं विधेम आदेवानामपि पञ्चामगन्मयच्छट्नवामतदनुप्रबोधन् आज्ञर्विद्वान् स यजात्स्येदभोतासो अनभरान् स ऋतोन् कल्पयाति यद्वारिष्ठं नरग्नये बृहदच्च विभावसो व्रीहिवत्त्रग्रयत्वद्वादावीरे आग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गान् विश्वा ओष्टपृथ्वे अवलानपूर्वे भवातोकायतनया यशय्यो त्वमग्ने प्रतपासि देवामर्त्येष्वा त्वयि यज्ञेष्येभ्यः यर्वा वयं प्रभिनामवृतानि विदुषान् देवा विदुषाः
कल्पयाति विषयत्वा कल्पयाति हरिः ओम् शिशिशानो वृषभो न युग्मोघनाघनः शोभनश्चर्षणीनाम् सङ्क्रन्दनानि विषये कवीरः शतगं सेनादयत्साकमिन्द्रः सङ्क्रन्दनेनानि निषेण विष्णुना युद्धानेन दृश्यवनेन विष्णुना तदिन्द्रेण देवतत्सह द्वैयो नरयिषुवस्तेन विष्मा स ईश्वरस्त्रैश्वनिसंज्ञभिर्वशे सग्रस्रष्टा स युत इन्द्रो गणेन सर्वं सृष्टयेत् सोमपाबाहुषद्यो धन्वा प्रतिहिताभिरस्ता बृहस्पते बलिदीयारथेन रक्षो मामित्रागुम् अवबाधमानः प्रपञ्चस्येन प्रवृणायुधाजयन्नस्माकमेभ्यविदारथानाम् गोत्रविदङ्गोविदं वज्रभावञ्जयन्तमध्वप्रवृणन्तमोजसा हेमकं सजातानुवीरयध्वमिन्द्रकं सकायो सगोरध्वम् बलविज्ञायस्तविरप्रवीरः सहस्वान् वाजे सह मानवुग्रः अभिवीरो अभिवीराभिर्वत्पासहोरावेत्रमिन्द्रतमादिष्टगोविदे अभिगोत्राणि सहसा गाहमानो वीरः शतमन्युरिन्द्रः दोष्यवनप्रणाशाडयुध्यो इन्द्र आसान्नेता बृहस्पति दक्षिणा यज्ञः पुरहेतु सोमः देवसेनानामधिपञ्चधीनान् जयन्तीनां मरुतो यद्वग्रे इन्द्रस्य वृष्णो वरुणस्य राज्य आदित्यानां मरुतागं शब्दमुग्रम् महामनसां भुवनश्च मानां गोत्रो देवानां जयतामुदस्मात् अस्माकमिन्द्रः समृतेषु ध्वजे भस्माभियायिषभस्ताजयन्तो अस्माकं वीरा उत्तरे भवन्भस्मानुदेवा अवधावेषो उद्धरजयमघवन्नाय धान्यत्सत्त्वनां नामकानां महारुषे वज्रग्रहन् वाजिनां यद्रतानां जयनामेतु घोषः उपप्रेतजयता नरस्थिरावस्वन्तु भावः इन्द्रो वशर्म यच्छत्वना ऋष्याग्रासत अवदृष्टा परापतशरभ्ये ब्रह्मजगंसिता गच्छामित्रां प्रविशमेषां चञ्चनोच्चिषः मर्माणि ते मर्मविश्चादयामि सोमस्त्वाराजामृतेनाभिवस्वा पुरोर्वरीयो वरिमस्ते अस्तु जयन् धन्वामनुमदन्तु देवाः यत्रवाणाः संवदन्ति कुमाराभिषिखानिव इन्द्रो नक्षत्र यत्रः विश्वाः शर्म यच्छतो नमस्ते रुद्रमन्यव उदो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः या तैष शिवतमा शिवं
पुरुषं जगत् शिवेन मनसा गिरिशाक्षावदामसे यथा न सर्वमिज्जगदयक्ष्मकं सुमना असत् अध्यवोचनति भक्ता प्रथमो देव्याभिषके अहेकश्च सर्वान् जम्बयन् सर्वाश्च यातु धान्यः असंव्यस्थां सुमङ्गलः ये क्षेमागं रुद्रा अभितो दीक्षश्रुता सहस्रशो वैशाखं वेदयेमहे असव्योपसर्पविलीलग्रीभो विलोहितः उदैरं गोपादृशन्नदृशन्नुदाद्यः उदैनं विश्वाभूतानि सदृष्टा मृणयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदुषे अथो ये अस्य सत्त्वानो वन्द्येभ्यो नमः प्रपञ्च तन्मनस्त्वमुभयोराज्ञयोज्या याश्च मे हस्त इषवः पदाता भगवो वप अवदत्य तनुस्त्वं सहस्राक्षशतेषु ते निषेध्य कल्याणामुखा शिवो नः सुमना भव निर्जन्दनः कपर्दिनो विशल्या बाणवागुम् उत अनेरन्नस्य च पुरस्य निषङ्गभिः याते हेदर्मे दृष्टमहस्ते बभूमते धनुः तया स्वान् विश्वतस्त्वमयर्मया परिभुजा नमस्ते अस्त्वायुधाय नारदाय कृष्णवे उभाभ्यामुदते नमो भावभ्यान्तवदन्वने हरिते धन्मनो हेरिरस्मान् मृणक्तु विश्वतः अथो यदि दुरितमाने अस्मन्निदेहितं नमो हिरण्यवाहवे सेनान्ये दिशां जपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्मिञ्जराय द्विषेमदे पथीनां पतये नमो नमो बभ्लजाय विद्यादिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्ये जगदां पतये नमो नमो रुद्राय तथा विनेक्षेत्राणां पतये नमो नमः सूताय हन्याय वनानां पतये नमो नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुमण्डये वारिवस्तुताय उपधीनां पतये नमो नमो उच्चैर्घोषाय क्रन्दयने पत्तीनां पतये नमो नमः कृष्णभीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निर्व्याधिनः व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिणे सेनानां पतये नमो नमो निषङ्गिण इषुगिमते तस्कराणां पतये नमो नमो पञ्चते परिपञ्चते सायूरां पतये नमो नमो निषेधवे परिसराय अरण्यानां पतये नमो नमः शिखाभ्यो जिगागुमुखभ्यो वृष्णतां पतये नमो नमः शिमभ्यो नक्तञ्जनभ्यः प्रकृन्दानां पतये नमो नमः उष्णीषिणे गिरिचराय कुलुञ्जानां पतये नमो नमः इषुमभ्यो धन्वाभिभ्यश्च वो नमो नमः आदन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वमभ्यो जाग्रद्भ्यश्च वो नमो नमः स्थितभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नमः आर्याधिनेभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यश्च गंहतेभ्यश्च वो नमो नमः कृष्येभ्यो कृष्यपतिभ्यश्च वो
वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहेतभ्यश्च वो नमो नमः दक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईश्वरेभ्यो धन्वकृभ्यश्च वो नमो नमः मृगयुभ्यश्वरेभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपद्मये च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शटिभित्राय च नमो मेदुट्टमाय च शमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिशीलने च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः आशवेगाजिराय च नमः शीघ्रियाय च शीघ्राय च नमः भोग्याय च वस्वन्याय च नमः स्वादस्याय च द्वेद्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पौर्ध्वजाय च परजाय च नमः मध्यमाय च प्रगल्भाय च नमः जगन्याय च वज्र्याय च नमः सोऽभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नमः वर्याय च कल्याय च नमः स्वाप्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वभिन्धते च नमो वर्मिणे च वरोधिने च नमो बिल्मिने च कवचिने च नमः शूराय च स्वगसेनाय च नमो दुर्दभ्याय च हनन्याय च नमो दृष्टवे च प्रदुषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च चुतिमते च नमः तीक्ष्णे च वेदायुधिने च नमः स्वायुधाय च सुसन्वने च नमः श्रुत्याय च वज्राय च नमः पाद्याय च देव्याय च नमः सोऽध्याय च सरस्याय च नमः नाद्याय च वैशन्ताय च नमः स्वोऽप्याय च वज्राय च नमो वस्याय च वस्याय च नमो वेद्याय च विद्युद्याय च नमः शीघ्रियाय च लभ्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः शङ्खाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे बलाय च दूरे बलाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः तेज्याय च कोल्याय च नमः पार्याय च भार्याय च नमः प्रचरणाय रोत्तरणाय च नमः आर्याय च लाद्याय च नमः शव्याय च भेन्द्याय च नमः स्थितव्याय च प्रभाव्याय च नमः हिरण्याय च प्रवच्याय च नमः किरंशिलाय च क्षेणाय च नमः कपद्मये च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमः स्थल्व्याय च गेद्याय च नमः काट्याय च कपरेठाय च नमः हृदयाय च निवेष्ट्याय च नमः पादं सद्याय च रजस्याय च नमः षष्ट्याय च हरिद्याय च नमो लोप्याय च लप्याय च नमः ओर्व्याय च सोर्व्याय च नमः पर्ण्याय च वर्णसद्याय च नमो मधुरमाणाय च विघ्नते च नमः आर्किधते च प्रक्यधते च नमः वक्किरिकेभ्यो देवानागो हृदयेभ्यो नमो विद्येनकेभ्यो नमः विचिन्वत्येभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्येभ्यः गावे अन्धसर्पते नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्वारोमो येषां किञ्चनापवते याते रुद्रशिवा तनो शिवा विश्वाः भेषजी शिवा रुद्रस्य भेषजी तया नामृणधीवसे इमागो रुद्राय तपसे कपद्दिने क्षयद्वीराय प्रभरामहे मतिं यथा नश्यमदत्युपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरं ऋढानादभ्रातनामयस्तुते क्षयद्वीराय नमसा विधेमते यच्चं च योच्चमनुराय च पिता ततस्यामतवरुद्रः प्रणीतो मानभान्तमुदमानो अर्भकं मानमुक्षन्तमुदमानमुक्षितम्
मानवदे पितरं मोदमातरं प्रियामाणत्वनुवा रुद्रनीरिणः मानस्त्वके तनये मानहायुष्मानो गोष्मानो अश्वेश्वरीरिणः वीरान्मानो रुद्रभामितो वधेरहविष्मन्त्वा नमसा विधेमते आरात्ये गोग्नमुदमोरिषज्ञे केयप्पेराय सुन्नमस्मे देवसो रक्षाचनो अधिदेव भ्रोगणाचनशर्म यस्य द्विवरभाः सुहेष्टतङ्गर्तसनयुवानं मृगण्ड भीमौ महत्वमुग्रं मृडाचरितेरुद्रप्रवालान्यन्ते रतन्निवमन्तु सेनाः परिवारुद्रस्य वेदर्वृणन्तु हरिद्रेशस्य धर्मनिरधायोः अवस्थिरा भगवद्गस्तरश्वमेध्वस्तोताय तनयाय मृडया मेढप्रमशिवतमशिवानः सुमना भव अग्रमे रुद्र आयुधं निधाय कृत्यं वसान आचरपिनाथं विप्रदागहे विगिरिरविलोहित नमस्ते अस्तु भगवः यात्रे सहस्रगो हेतयोन्यमत्मन्निव बन्धुराः सहस्राणि सहस्रदा बाहुवास्तव हेतयः तावदामीशानो भगवः पराचीनामुदाकृते सहस्राणि सहस्रयो ये रुद्रादिभूम्याः प्रेरणागं सहस्रयो जने वदन्वानि जन्मसि अस्मिन् महत्यर्णवेन्दरिक्षे भवादि नीलग्रीवाश्च निकण्ठाः सर्वादलहनक्षमाचराः नीलग्रीवाश्च निकण्ठादिवमम रुद्रा उपस्मिताः ये विषयेषु संविञ्जरा नीलग्रीवा विरोहिताः ये भूतानामधिपतयो विशिखासक्रपद्दिनः ये अन्येषु विद्यन्ति पात्रेषु विपदा जनाने ये वसाम्पतिरक्षयैरभृतायव्युधः ये नेत्थानि प्रचरन्ति शिखामन्तानि शङ्किनः ये एतावन्तश्च भूयागुंसश्च विशारद्राविदद्गिरे प्रेरणागुंसहस्रयो जने वदन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं वातावर्षमिषवर्तेभ्यो दश प्राचेर्दश दक्षिणादश प्रदेशेर्दशो देशेर्दशोत्पात्तेभ्यो नमस्ते नामणयन्तु तेयं दृष्मायश्च नान्वेद्दिवं वाचं भेददामि त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिववन्दनान् मृत्यान्वक्षेयमाप्रदात् यो रुद्रो अग्नयो अप्सुयो रदेशयो रुद्रो विश्वा भुवना विवेशरस्मै रुद्राय नमोऽस्तु तमष्टकेयस्सुषस्सुगन्धायो विश्वस्य क्षेदिवेशरस्य यक्ष्वामहेशो मनसाय रुद्रं नमोऽभ्यदेवमसुरन्दुमस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेदयोऽयं शिवाभिमर्शनः एकसहस्रमहितमभाषा मृत्योमर्त्याय वन्द्रवे ताय यज्ञश्रमायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ भवतु सर्वो भुनक्तो सर्वेर्यङ्करमावहे यस्मिनावधेदवस्त्वमा विद्विषावहे ॐ शान्ति शान्ति शान्तिः गुरुर्वै वारुणिः वरुणं पितरमुपस
पुनरेव वर्णं पितरमुपससार भगवो ब्रह्मेति तमोहोवाच ब्रह्म विजिज्ञासस्व तमो ब्रह्मेति बोधप्यत सर्वस्तत्त्वा ज्ञानं ब्रह्मेति व्यजानात् विज्ञानात्येव खल्विमानि भूतानि जायन्ते ज्ञानेन जातानि जीवन्ते विज्ञानं प्रयन्त्यभिसंविशन्ति विज्ञाय देव वर्णं पितरमुपससार भगवो ब्रह्मेति तमोहोवाच ब्रह्म विजिज्ञासस्व तमो ब्रह्मेति बोधप्यत सर्वस्तत्त्वा आनन्द ब्रह्मेति व्यजानात् आनन्दाद्येव खल्विमानि भूतानि जायन्ते आनन्देन जातानि जीवन्ते आनन्दं प्रयन्त्यभिसंविशन्ति भार्गवे वारुणे विद्या प्रतिष्ठिता एवं वेद प्रतिष्ठते अन्नवानन्नादो भवति महान् भवते प्रजया पशवे ब्रह्मवर्चसेन महान्येत्या अन्नन्ननिन्द्यात् व्रता प्राणो वा अन्नम् शरीरमन्नादं प्राणे शरीरं प्रतिष्ठितम् शरीरे प्राणः प्रतिष्ठितः एतदन्नमन्ये प्रतिष्ठितम् एतदन्नान्ये प्रतिष्ठितं वेद प्रतिष्ठते अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिः ब्रह्मवर्चसेन आद्येत्या अन्नपरिचक्षिता व्रतम् वो वा अन्यम् ज्योतिरन्नादम् स्वच्छादैः प्रतिष्ठितम् ज्योतिष्यापः प्रतिष्ठिताः एतदन्नमन्ये प्रतिष्ठितम् एतदन्नमन्ये प्रतिष्ठितं वेद प्रतिष्ठते अन्नवानन्नादो भवति महान् भवति प्रजया पशुभिर्ब्रह्मवर्चसेन महान्येत्या अन्नं बहुगर्वेण व्रतम् जीवान्नम् आकाशो नादः व्यामाकाशे प्रतिष्ठितः आकाशे पृथिवी प्रतिष्ठिता
विन्दते रथसारो जुषस्वद्रविनो नमेधे मेधां महीन्द्रो दधातु मेधां देवी सरस्वती मेधां मे अश्विना उभामादत्तां पुष्करस्रजा अप्सरासु जया मेधागन्धर्वेषु जयन्मनः दैवी मेधा सरस्वती सामा मेधा सुरभिर्युषन विस्वाहा मेधा सुरभिर्विश्वरूपा हिरण्यवर्णा जगवीयकन्या ऊर्जस्वती पयसा विन्वमाना सामा मेधा सुप्रतीका जुषन्ता मयि मेधा मयि प्रजा मयि यज्ञस्तेजो दधातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु हृद्यास्महव्यैर्नमसोपसद्य मित्रं देवं मित्रदेयन्नोऽस्तु अनुराधान हविषा वर्धयन्तः शतन्येवेम शरदस्य वीराः नवो नवो भवति जायमानाः केतुर्दशा मेत्यग्रे भागं देवेभ्यो विदधात्यायन् प्रचन्द्रमा दीर्घमायुः विपिमे त्वापयस्वतीं देवानां धेनवं सुधुधामनपस्फुरन्तीं इन्द्रः सोमं पिबतो क्षेमो अस्तु नः हरिः नमो नमाप्याय हरिगोवर्धमानः यदा स्तोत्रभ्यो महिमोऽत्र रुजासि भूयिष्ठभाजो अधरेष्याम ब्रह्म प्रवादे स्मरन्नो महासीत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ। ॐ शान्ति शान्ति शान्तिः। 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 ॐ शान्ति शान्ति शान्ति